संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने इकारांत और उकारांत शब्दों का प्रथमा विभक्ति में एक वचन और बहुवचन रूपों का अभ्यास किया। इस पाठ में स्त्रीलिंग रूपों का भी जानकारी प्राप्त करेंगे। नमस्कारः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतन पाठे इकारांत पुल्लिंग शब्दानाम् अभ्यासं कृतवन्तः। उदाहरणार्थं हरिः गच्छति, हरयः गच्छन्ति एवं एकवचने बहुवचने च ज्ञातवन्तः। इदानीं तस्य पुनस्मरणं कुर्मः। यथा हरिः गच्छति, हरयः गच्छन्ति। कपिः प्लवनं करोति, कपयः प्लवनं कुर्वन्ति। अरिः युद्धं करोति, अरयः युद्धं कुर्वन्ति। एतादृशानि वाक्यानि वदन्ति वा? वदतु। कपिः आरोहति, कपयः आरोहन्ति। सेनापतिः चर्चां करोति, सेनापतयः चर्चां कुर्वन्ति। ऋषिः श्लोकं वदति, ऋषयः श्लोकान् वदन्ति। ऋषिः श्लोकं वदति, ऋषयः श्लोकं वदन्ति। ऋषिः श्लोकं वदति, ऋषयः श्लोकं वदन्ति। हरिः खादति, हरयः खादन्ति। अतिथिः आगच्छति, अतिथयः आगच्छन्ति। अतिथयः आगच्छन्ति। अतिथिः आगच्छति, अतिथयः आगच्छन्ति। पतिः गच्छति, पतयः गच्छन्ति। मुनिः जपति, मुनयः जपन्ति। मणिः पतति, मणयः पतन्ति। अवधिः अस्ति, अवधयः सन्ति। व्याधिः पीडयति, व्याधयः पीडयन्ति। उत्तमम्। हरिः फलं पश्यति, हरयः फलं पश्यन्ति। मुनिः यज्ञं करोति, मुनयः यज्ञं कुर्वन्ति। कविः काव्यं लिखति, कवयः काव्यं लिखन्ति। यतिः ध्यानं करोति, यतयः ध्यानं कुर्वन्ति। गिरिः अस्ति, गिरयः सन्ति। ऋषिः तपति, ऋषयः तपन्ति। शंभुः, साधुः, शिशुः, गुरुः इत्यादयः उकारांत शब्दाः। एतेषाम् एकवचन रूपाणि वाक्यानि भवन्तः जानन्ति। एतेषां बहुवचन रूपाणि कथं भवन्ति पश्यामः। गुरुः, गुरवः। शंभुः, शंभवः। शिशुः, शिशवः। गुरुः, गुरवः वदन्तु। साधुः, भानुः, एवं उकारान्तस्य शब्दस्य रूपाणि भवन्ति। एतेषाम् इदानीं विशेष अभ्यासं कुर्मः। इदानीम् अहम् एकवचने वदामि, भवन्तः बहुवचने परिवर्त्य वदन्ति। यथा गुरुः, गुरवः। ज्ञातं वा? गुरुः, जन्तुः, बन्धुः, पटुः, सेतुः, शिशुः, अणुः, पिपासुः, साधुः, पशुः, बाहुः, क्रीडालुः, बिन्दुः, कृपालुः, मुमुक्षुः, उत्तमम्।
धातुः उत्तमम् इदानीम् एतेषाम् उपयोगं कृत्वा बहुवचने वाक्यानि वदामः यथा गुरुः पाठयति गुरवः पाठयन्ति शिशुः रोदनं करोति शिशवः रोदनं कुर्वन्ति वदन्तु चेष्टालुः चेष्टां करोति चेष्टालवः चेष्टां कुर्वन्ति उत्तमम् साधुः पश्यति साधवः पश्यन्ति पशुः चरति पशवः चरन्ति उत्तमम् बन्धुः गच्छति बन्धवः गच्छन्ति प्रभुः पालयति प्रभवः पालयन्ति शिशुः पतति शिशवः पतन्ति उत्तमम् गुरुः बोधयति गुरवः बोधयन्ति उत्तमम् क्रीडालुः क्रीडति क्रीडालवः क्रीडन्ति उत्तमम् धातुः अस्ति धातवः सन्ति उत्तमम् कृपालुः कृपां दर्शयति कृपालवः कृपां दर्शयन्ति अणुः पतति अणवः पतन्ति साधुः सत्कार्यं करोति साधवः सत्कार्यं कुर्वन्ति शिशुः चेष्टां करोति शिशवः चेष्टां कुर्वन्ति शम्भुः नृत्यति शम्भवः नृत्यन्ति पटुः अस्ति पटवः सन्ति पशुः तृणं खादति पशवः तृणं खादन्ति उत्तमम् सेतुः सम्यक् अस्ति सेतवः सम्यक् सन्ति उत्तमम् संस्कृते कति वचनानि सन्ति तानि कानि उत्तमम् इदानीं वयं गुरु इत्यादि शब्दानाम् एकवचनं ज्ञातवन्तः बहुवचनं ज्ञातवन्तः इदानीम् उकारान्त शब्दानां द्विवचनस्य अभ्यासं कुर्मः गुरुः एकवचनं गुरु द्विवचनं शम्भुः एकवचनं शम्भू द्विवचनं शिशुः एकवचनं शिशु द्विवचनम् एवं गुरु शम्भू शिशु एतानि सर्वाणि द्विवचनरूपाणि उकारान्त पुल्लिंग शब्दानां प्रथमा विभक्तौ एवं रूपाणि भवन्ति गुरुः गुरु गुरवः शम्भुः शम्भू शम्भवः एवं वयम् इदानीं वदामः गुरुः गुरुः गुरु गुरवः एवं वदन्तु ज्ञातं वा गुरुः जन्तुः बन्धुः पटुः सेतुः शिशुः अणुः पिपासुः साधुः पशुः बाहुः बाहुः बाहू बाहवः पुनः वदन्तु बाहुः क्रीडालुः बिन्दुः कृपालुः मुमुक्षुः धातुः बहु समीचीनम् एवं पुल्लिंगे उकारान्त शब्दानां रूपाणि इदानीं भिन्नरीत्या अभ्यासं कुर्मः गणद्वयं कुर्मः एकः गणः प्रश्नं पृच्छति इत्युक्ते एकवचने एकं वाक्यं वदति तस्य बहुवचनवाक्यं समूहरीत्या वदन्ति पुनः अत्र एकः एकं वाक्यम् एकवचने वदति सः गणः बहुवचने परिवर्त्य वदति ज्ञातं वा आरम्भं कुर्मः साधुः जपं करोति गुरुः बोधयति गुरवः
बोधयन्ति शिशुः रोदनं करोति शिशवः रोदनं कुर्वन्ति पटुः अस्ति पटवः सन्ति क्रीडालुः क्रीडति क्रीडालवः क्रीडन्ति शिशुः पतति शिशवः पतन्ति पशुः जलं पिबति पशवः जलं पिबन्ति चेष्टालुः चेष्टां करोति चेष्टालवः चेष्टां कुर्वन्ति पुनः चेष्टालवः चेष्टां कुर्वन्ति प्रभुः धनं यच्छति प्रभवः धनं यच्छन्ति बन्धुः आगच्छति बन्धवः आगच्छन्ति ऋतुः परिवर्तते ऋतवः परिवर्तन्ते मुमुक्षुः मोक्षम् इच्छति मुमुक्षवः मोक्षम् इच्छन्ति शंभुः, विष्णुः, शिशुः आदि उकारांत पुल्लिंग शब्द है। इनका बहुवचन रूप शंभवः, विष्णवः, शिशवः ऐसे होंगे। इदानीम् अन्यविध शब्दानाम् अभ्यासं कुर्मः। नीतिः, रीतिः, भक्तिः, शक्तिः, युक्तिः इत्यादयः शब्दाः सन्ति। एते किमन्त शब्दाः? उत्तमम्। एते इकारान्त स्त्रीलिंग शब्दाः। एकवचने रीतिः, बहुवचने रीतयः। नीतिः एकवचने, बहुवचने नीतयः। शक्तिः एकवचने, बहुवचने शक्तयः। शक्तिः शक्तयः, नीतिः नीतयः, युक्तिः युक्तयः, भक्तिः भक्तयः, तृप्तिः तृप्तयः, भित्तिः भित्तयः, आकृतिः आकृतयः, विकृतिः विकृतयः। उत्तमं, जानन्ति। एतेषां विशेष अभ्यासं कुर्मः। नीतिः नीतयः वदन्तु। नीतिः नीतयः, बहुवचने वदन्तु। नीतिः नीतयः, स्मृतिः स्मृतयः, रीतिः रीतयः, धूलिः धूलयः, ओषधिः ओषधयः, जातिः जातयः, पद्धतिः पद्धतयः, तिथिः तिथयः, रात्रिः रात्रयः, कृतिः कृतयः, वीथिः वीथयः, रीतिः रीतयः, श्रेणिः श्रेणयः, व्यक्तिः व्यक्तयः, पंक्तिः पंक्तयः, भित्तिः भित्तयः। एवं बहुवचने रूपाणि भवन्ति। इकारान्त स्त्रीलिंग शब्दानाम् एकवचनस्य रूपं ज्ञातवन्तः, बहुवचनस्य रूपमपि ज्ञातवन्तः। इदानीं वाक्यरीत्या अभ्यासं कुर्मः। यथा नीतिः उत्तमा अस्ति, नीतयः उत्तमाः सन्ति। व्यक्तिः शक्तिं प्रदर्शयति, व्यक्तयः शक्तिं प्रदर्शयन्ति। व्यक्तिः उन्नता अस्ति, व्यक्तयः उन्नताः सन्ति। एतादृशवाक्यानि वदन्ति वा? भित्तिः पतति, भित्तयः पतन्ति। उत्तमम्। नीतिः अस्ति, नीतयः सन्ति। उत्तमम्। ओषधिः सम्यक् अस्ति, ओषधयः सम्यक् सन्ति। पद्धतिः उत्तमा अस्ति, पद्धतयः उत्तमाः सन्ति। जातिः अस्ति, जातयः सन्ति। पुनः वदतु। जातिः अस्ति, जातयः सन्ति। जातयः सन्ति। पुनः वदतु। जातिः अस्ति, जातयः सन्ति। कृतिः सम्यक् अस्ति, कृतयः सम्यक् सन्ति। उत्तमम्। धूलिः अस्ति, धूलयः सन्ति। श्रेणिः उन्नता अस्ति, श्रेणयः उन्नताः सन्ति। उत्तमम्। रीतिः अस्ति, रीतयः सन्ति। बहु उत्तमम्। प्रीतिः विभिन्ना अस्ति,
रीतयः विभिन्नाः सन्ति। तिथिः परिवर्तते, तिथयः परिवर्तन्ते। उत्तमम्। ओषधिः अस्ति, ओषधः सन्ति। ओषधयः सन्ति। पुनः वदतु। ओषधिः अस्ति, ओषधयः सन्ति। उत्तमम्। व्यक्तिः गच्छति, व्यक्तयः गच्छन्ति। रात्रिः भवति, रात्रयः भवन्ति। मतिः, नीतिः, शक्तिः आदि इकारांत स्त्रीलिंग शब्द है। इनका बहुवचन रूप मतयः, नीतयः, शक्तयः ऐसे होते हैं। इकारांत स्त्रीलिंग शब्दानाम् एकवचनमपि ज्ञातवन्तः, बहुवचनमपि ज्ञातवन्तः। द्विवचनं कथं भवति इति जानीमः। नीतिः एकवचनं, नीति द्विवचनं। रीतिः एकवचनं, रीति द्विवचनं। स्मृतिः स्मृति, रीतिः रीति, धूलिः धूली, ओषधिः ओषधि, जातिः जाति, पद्धतिः पद्धति, तिथिः तिथि एवं रूपाणि भवन्ति। वयमिदानीम् एकं सुभाषितं शृणुमः। विद्यानां नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनं। विद्या भोगकरी यशः सुखकरी, विद्या गुरूणां गुरुः। विद्या बन्धुजनो विदेशगमने, विद्या परा देवता। विद्या राजसु पूज्यते, न तु धनं। विद्या विहीनः पशुः, विद्या विहीनः पशुः, पशुः। विद्यानां नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनं। विद्या भोगकरी यशः सुखकरी, विद्या गुरूणां गुरुः। विद्या बन्धुजनो विदेशगमने, विद्या परा देवता। विद्या राजसु पूज्यते, न तु धनं। विद्या विहीनः पशुः, विद्या विहीनः पशुः, विद्या विहीनः पशुः। सुभाषितस्य अर्थः एवमस्ति। एतस्मिन् सुभाषिते सुभाषितकारः विद्यायाः महत्त्वं वर्णयति। विद्या मनुष्याय किं किं सौविध्यं कल्पयति इति विषये विस्तरेण वदति। विद्या नरस्य रूपं ददाति। विद्या नरस्य विदेशगमनसमये बन्धुः इव साहाय्यं करोति। विद्या भोगं ददाति, सुखं ददाति। विद्या गुरूणां गुरुः अस्ति। विद्या श्रेष्ठा देवता अस्ति। विद्या यथा रक्षितं धनम् आपत्काले मनुष्यं रक्षति, तथैव मनुष्यं रक्षति। विद्या अस्ति चेत् राजास्थाने सम्मानं लभ्यते। एवं विद्यावान् समाजे शोभते। विद्यारहितः कथं भवति इति सुभाषितकारः एकवाक्येन सम्यक् निन्दति। विद्याविहीनः पशुः
अतः सर्वैः अपि विद्या संपादनीया। इस सुभाषित में विद्या का महत्व का वर्णन है। विद्या से मनुष्य का रूप बढ़ जाता है। विद्या मनुष्य का गुप्त धन है। विद्या भोग, कीर्ति, सुख आदि देती है। विद्या गुरुओं का भी गुरु है। विदेश प्रवास में भी विद्या बंधुजन के जैसे सहायता करती है। विद्या परादेवता है। राजा महाराजा भी विद्या का ही आदर करते हैं। जो विद्या विहीन होता है वो पशु समान होता है। अहम इदानीम एकां कथां वदामि। वास्तविकः ज्ञानी कथं भवति इति विषये एषा कथा अस्ति। कणादः एकः महर्षिः। सः एकस्मिन् ग्रामे वसति। ग्रामात् अनतिदूरे एकं कुटीरं कृत्वा तत्र तस्य तपः इत्यादिकं करोति। सः उपदेशे अत्यन्तं निपुणः, परोपकारी च। एतत् कारणतः तस्य ख्यातिः प्रसृता। न केवलं ग्रामे, ग्रामं परितः ग्रामेषु, परन्तु बहुदूरस्थग्रामेषु अपि तस्य ख्यातिः प्रसृता। क्रमशः महाराजः अपि तस्य ख्यातिविषये शृणोति। महान् दाता अस्ति, परोपकारी अस्ति, अत्यन्तं श्रेष्ठरीत्या उपदेशं करोति इत्यादि विषये सः प्रसिद्धः इति महाराजः शृणोति। महाराजस्य चिन्ता एवं भवति, सत्यं मम राज्ये एकः उत्तमः विद्वान् अस्ति। एतत् मम सौभाग्यम्। अहं तम् अत्र राजास्थानम् आहूय सम्मानयामि इति चिन्तयति। सः स्वमन्त्रिणम् आह्वयति। भोः मन्त्रिन्, अस्माकं राज्ये तस्मिन् ग्रामे सः महर्षिः वसति, तम् अत्र आह्वयतु, अहं सम्मानयितुम् इच्छामि इति वदति। सः मन्त्री वाद्यघोषसहितं महर्षेः आश्रमं गच्छति। प्रणम्य वदति, भोः ऋषिवर्या, भवान् अस्माकं राजास्थानम् आगच्छतु, अस्माकं महाराजः भवन्तं द्रष्टुम् इच्छति। तदा महर्षिः वदति, भोः अहं तत्र आगन्तुं न इच्छामि। भवतः महाराजस्य मम दर्शनाकाङ्क्षा अस्ति चेत् सः एव अत्र आगच्छतु इति ऋषिः वदति। तदा मन्त्री पुनः वदति, भोः सः महाराजः अस्ति, यदि महाराजस्य वाक्यं भवान् न शृणोति एतत् तस्य अपमाननाय भवति, अतः कृपया भवान् आगच्छतु। तदा ऋषिवर्यः वदति, भवान् यदि मां बलात् नयति तर्हि मम अपमाननं भवति। एवं वदति महर्षिः। तदा मन्त्री मौनेन ततः निर्गच्छति। महाराजस्य समीपे तथैव निवेदयति। तदा महाराजः चिन्तयति, अहमेव महर्षेः कुटीरं गच्छामि। सः महर्षेः कुटीरं गच्छति। प्रणम्य वदति, भोः ऋषिवर्या, भवान् अत्यन्तं श्रेष्ठज्ञानी अस्ति। भवान् मम राज्ये वसति इति मम गौरवदायकः विषयः। भवतः विषये अहं बहु श्रुतवान् अस्मि। भवान् उत्तमः उपदेशकः, अतः अहं भवन्तं सम्मानयितुम् इच्छामि इति। तदा महर्षिः पृच्छति, भवान् किमर्थं मम सम्माननं करोति? तदा महाराजः वदति, भोः जनाः वदन्ति भवान् कियान् गौरववान् अस्ति, सद्गुणवान् अस्ति, कीदृशम् अत्युत्तमम् उपदेशं ददाति, एतत् सर्वमपि अहं श्रुतवान्, अतः अहं भवन्तं सम्मानयितुम् इच्छामि। एतेन सह वज्रवैडूर्यादिभिः पूर्णानि पात्राणि अहं भवतः कृते उपायनरूपेण दातुम् इच्छामि इति महाराजः वदति। तदा ऋषिः वदति, भोः भवान् तु जनानां वचनं श्रुत्वा मां सम्मानयितुम् इच्छति। जनाः मम विषये उत्तमवचनानि उक्तवन्तः, तत्कारणतः सम्मानयितुम् इच्छति। यदि जनाः मम विषये निन्दावचनानि अवदिष्यन् भवान् मम सत्कारं न अकरिष्यत्। भवान् जनानां वचनानुगुणं मम विषये चिन्तयति। एतादृशसमये
अहम भवतः उपायनादिकं नैव स्वीकरोमि। यः जनानां वचनानुगुणं स्व अभिप्रायं निर्माति तस्य विषये मम उत्तमः अभिप्रायः नास्त्येव इति वदति। अतः सः वदति पुनः ऋषिः, अहं भवतः वज्रवैढूर्यादिकमपि नैव स्वीकरोमि इति वदति। तत् श्रुत्वा महाराजः चिन्तयति, एषः महर्षिः वास्तविकः ज्ञानी अस्ति। अनन्तरं सः महर्षेः पादयोः प्रणम्य प्रत्यागच्छति। कथायाः अर्थं ज्ञातवन्तः किल? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए